നമസ്കാരം ഏവർക്കും മന്ത്രാക്ഷരിയിലേക്ക് സ്വാഗതം ദേവി ദീമാമ്യം മധ്യമ ചരിതം ദ്ദീയോധ്യുരസൈവൃഷിമൂദ്യുദ്ദം ദേവാനാം രാമതിപേവാ താസുരൈർ മഹാവീര്യ देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रोभून्महिषासुरः तदः पराजिदा देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गदास्तत्र यत्रेश गरुडध्वजौ यदा वृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशा कदामासुर देवाभिभवविस्तरं सूर्यन्द्राज्ञनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवादितिष्ठति स्वर्गान्निराकृताः सर्वे तेन देवगणाभुवि विचरन्ति यथामर्त्या महिषेण दुरात्मना सर्वम् अमरारिविजेष्टिदं शरणं च प्रपन्नाः स्मो वदस्तस्य विजिन्दिदा इत्थं निशम्य देवानां भजांसि मधुसूदनः चकारकोपं शम्भुश्च भृगुडीकुटिलाननौ ततोदिकोपपूर्णस्य चक्रिणो वदनातदः निश्चक्राममहत्तेजो ब्रह्मण शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरदः निर्गतं सुमहत्तेजः तच्चैक्यं समगच्छद अदीव तेजसकूढं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वाला अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्तं तदभून्नारी व्याप्तलोकत्रयं द्विषा दभूच्चाम्भवं तेजस्तेनाजायद तन्मुगं याम्येन केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युक्मं मध्यमैन्द्रेण चाभवत् അരുണേന ചംഘോരു നിദംബസ്തേജസു ബ്രഹ്മണസ്തേജസ പാദ തദംഗുലയർ തേജസ വസൂന്നുല കൗബേരേണാസിദൂധ പ്രേജസരിയം യജ്ഞജസ भ्रुवौ च सन्ध्ययोस्तेज श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिव तद समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्यमुदं प्रापुरमरामहिषार्धिधाः शूलं शूलादिनिष्कृष्य ददौ तस्यै पिनागद्र चक्रं त कृष्णः समुत्पाड्य स्वचक्रदः शङ्गं च वरुणः शक्तिं ददौ तस्यै हुदाशनः मारुदो दत्तवांश्चापं बाणपूर्णे तदुषुदिं वज्रमिन्द्रसमुत्पाड्य ददौ तस्यै सहस्राक्षो घण्टामैरावताज्जगात् कालदण्डाद्यमोदण्डं पाशं चाम्बुपदिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूभेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् गड्गम् स्याश्चर्म च निर्मलं क्षीरोदश्चामलं हारमजरे च तदाम्बरे चूडामणिं तदा दिव्यं कुण्डले कडकानि च अर्धचन्द्रं तदा दिव्यं केयूरान् सर्वबाहुषु नूभुरौ विमलौ तद्वौ ग्रैवेयगमनुत्तमम् अङ्गुलीयगरत्नानि समस्ता स्वुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाधिनिर्मलं प्राण्यानेकरूपाणि तदा भेद्यं च दंशनम् अम्लानपङ्कजामालां शिरशुरसि चाबराम् अधद्धज्जलधिस्तस्यै पङ्कजं हिमवान् वाहनं सिंहम् रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनादिभः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै धर्तेय प्रतिवीमिमाम् अनैरभिसुरैर्देवी भूषणैरायुधस्तदा सम्मानिदाननादोच्चैः साट्टहा संमुहुर्मुहुः तस्यानादेन घोरेणा कृष्णमापूरिदं नभः अमायदादिमहता प्रतिशब्दो महानभूत् नभूत् चुक्षुभुः सकलालोगा समुद्राश्च च गम्भीरे च जालवसुधाचेलु सकलाश्च महीधराः जयेदि देवाश्च मुदा तामूजुः सिंहवाहिनीं तुष्टुवुर्मुनयैश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यमरारयः सन्नद्धागिलसैन्यास्ते समुत्तस्तुरुधायुधाः आकिमेददि क्रोधा भाष्यमहिषासुरः अभ्यदावदतं शब्दम् अशेषेषैरसुरैहृदः सददर्श तदो देवीं व्याप्तलोकत्रयां तिषा पादाक्रान्त्यानदभुवं किरीटोल्लिघिदाम्बरां क्षोभिताशेषपातालां शोभुजसहस्रेण समन्धाद्वाप्य संस्थितां तदप्रववृदे युद्धं तया देव्यासुरद्विषां तस्त्रास्त्रैर्बहुधा मुक्तैरादिदीपिदधिगन्धरं महिषासुरसेनानिः चिक्षुराज्ञो महासुरः चाबरश्चान्ये चाबरश्चान्यैश्चतुरङ्गबलान्निदः रथानामयुधैः षड्भिरुदग्राग्यो महासुरः अदुत्यधायुधानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुधैरसिलोममहासुरः अयुधानां शदै षड्भिर्भाष्कलो युयुधेरणे गजवाजिसहस्रौघैरनेघैः मृदोरदानां मृदो रथानां कोट्या च युद्धे तस्मिन्न युध्यत बिढालाघ्यो युधानां च पश्चाशद्भिरधायुधैः युधे संयुगे तत्र रथानां परिवारिधः अन्ये च तत्रायुधशो रथनागाहयेहृदः युदुः संयुगे देव्या सह तत्र महासुरः कोटिकोटिसहस्रैस्तु प्रधानां दन्दिनां तदा हयानां च वृदो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तदा युयुदुः संयुगे देव्या गड्गैः परशुपट्टिशैः केशिश्च शिक्षिभुःशक्तिः केचित्पाशांस्तथा परे देवीं गद्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः साभिदेवी तदस्तानि शस्त्राण्यास्त्राणि चण्डिका लीलैव प्रजिच्छेद निजशस्त्रास्त्रवर्षिणि अनायस्तानना देवी स्तूयमानासुरर्षिभिः ोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरि सोऽभि क्रुद्धो दुदसडो देव्यावाहनकेसरी चचारासुरसैन्येषु वने शिवहुदाशनः हुदाशनः श्वासान्मुजेयांश्च युध्यमानारणेऽम्बिगा ते एव गणाशदसहस्रशः युयुदुस्ते परशुभिर्भिन्दि पालासि पट्टिशैः नाशयन्दोऽसुरगणान् देवी शक्त्युबबृंहिदाः अवादयन्तपटहान् गणाः शङ्गांस्तदा परे मृदङ्गाश्च तदैवान्ये तस्मिन् युद्धमहोत्सवे तदो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः गड्गादिभिश्च शदशो निजगानमहासुरान् पादयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयद् ये कृतास्तीक्ष्णैः गड्गपादैस्तदा परे गदया वे मुश्च केजिद्रुधिरं मुसलेन भृशं हदाः के जिन्निपदिता भूमौ भिन्नाशूलेन वक्षसि निराकृता शरौघेण कृता के सेनानुकारिण प्राणान् जुस्त्रितशार्दनाः केषाञ्चिद्बाहवश्चिन्ना ग्रीवास्तदा परे चिरांसि पेदुरन्ये शामन्ये मध्ये विधारिताः विश्चिन्नजङ्गास्त्वपरे पेदुरुर्व्यामहासुराः एकबाह्वक्षिचरणाः केचिद्येव्यादिदाकृदाः चिन्नेपि चान्ये शिरसि परिदाः पुनरुत्थिदाः बन्दायुयुदुर्देव्या गृहीतपरमायुधाः ननृदुश्चाभरे तत्र युद्धे तूर्यलया श्रिदाः कबन्दाश्चिन्नशिरसः षड्गशक्त्युष्टिपाणयः तिष्ठतिष्ठेदिभाषन्तो देवी मन्ये महासुराः पादिधैरदनागाशैरःसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्रा शोणिधौगा महानद्यः सद्यस्तत्र विशुस्रुवुः क्षणेन तन्महासैन्यमसुराणां तदाम्बिका निन्ये क्षयं यदा वह्निस्तृणदारुमहाचयं स च सिंहो महानाद मुल्सृजन्दुदकेसरः वीरेभ्योऽमरारीणामसूनिव विजिन्वदि देव्या तत्र कृतं युद्धं तदा सुरैः यदैनां तुष्टुवुर्देवाः पुष्पवृष्टिमुजोदिवि इति श्रीमार्कण्डेयपुराणे सावर्णिके देवी देवीमाहात्म्ये महिषासुरसैन्यवधो नाम द्वियोऽध्यायः द्वियोऽध्यायः महिषासुरवदः शिरुवाजा निहन्यमानं तल्सैन्यमवलोक्यमहासुरः सेनानीश्चिक्षुरः को बाद्ययौ यो दुमदाम्बिकां स देवीं सुरः यदा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः तस्य चित्वा तदो देवी लीलयैव शरोकरान् जगानतुरगान् बाणैरन्धारं चैव वाजिनां चेद च धनुसद्यो ध्वजं चाधिसमुच्छ्रितं विव्याद चैव गात्रेषु चिन्नदन्वानमाशुघैः सचिन्नदन्वाविरधो हदाशो हदसारधिः अभ्यधा वदातां देवीं गड्गचर्मधरोऽसुरः सिंहमाहत्य गड्गेन तीक्ष्णधारेण मूर्धनि आजगानाभुजे सव्ये देवीमप्यधिवेगवान् तस्य गड्गो भुजं प्राप्य पफालनृपनन्दन तदो जग्राहशूलं स को बादरुणलो जनः चिक्षेभ च तदस्तस्तु भद्रकाल्यां महासुरः जाज्वल्यमानां तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदा पदच्चूलं देवी शूलममुञ्जद तच्च ददा शूलं स च महासुरः हदे तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगामगजारूढः चामरस्त्रिदशार्धनः सोऽभिशक्तिं मुमोचाद देव्यास्तामम्बिगादृदं हुङ्गाराभिहतां भूमौ पादयामास निष्प्रभां भग्नां शक्तिं निपदितां दृष्ट्वा क्रोधसमन्निधः चिक्षेवा चामर कूलं बाणैस्तदभि सा चिन्नद् बाहुयुद्धेन युयुधे तेनोश्चैस्त्रिदशारिणा दमानौ तदस्तौ तु तस्मान्नागान्महि गतौ युयुदादेदि संरब्धौ प्रहारैरधि दारुणैः तदो वेगाग्रमुत्पत्य निबत्य च मृगारिण करप्रहारेण शिरश्चामरस्य पृथक् उदग्रश्चरणे देव्या शिलावृक्षादिबिर्हदः दन्तमुष्टितलैश्चैव कराळश्च निपादितः देवी कृद्धागदापादैश्चूर्णयामासचोद्धतं बाष्कलं भिन्दिपालेन बाणैस्ताम्रं तदान्तकम् उग्रास्यमुग्रवीर्यं च तदैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जगानपरमेश्वरी विधालस्यानिनाकायात् पादयामास वैशिरः दुर्धरं दुर्मुगं चोभौ शरैर्निन्येयमक्षयं एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण परान् लाङ्गुलदाडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांक्षितपरान् नादेन भ्रमणेन च निश्वासपवने नान्यान् पादयामास भूदले निभात्यप्रमदानी ग्यदावदसोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे तदोऽम्बिगा सोऽपि कोपान्महावीर्यः गुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वदानुश्चां शिक्षेभजननाद च वेगभ्रमणनिक्षुण्णा महीतस्य व्यशीर्यत लाङ्गुलेनाहतश्चाब्धिः प्लवयामास सर्वदः धृतशृङ्गविभिन्नाश्च गण्डं गण्डं ययुर्घनाः श्वासानिलास्ताः शदशो निभेदुर्नभसोऽ जलाः महासुरम् दृष्ट्वा स चण्डिका कोपं तद्वधाय तदाकरोत् साक्षित्वा तस्य वैपाशं तं बभन्दमहासुरं तद्याजमाहिषं रूपं सोऽबन्धो महामृदे तदः सिंहो भवल्सद्यो यावत् तस्याम्बिगाशिरः चिन्नति तावत्पुरुष गड्गपाणीरदृश्यद तद एवाशुपुरुषं देवी चिच्छेदसायगैः तं गड्गचर्मणा सार्धं तदः सोभून्महागजः परेण च महासिंहं तं च गर्षज गर्जज देवी गड्गेन निरगृन्दद तदो महासुरो भूयो माहिषम्बुरास्तिदः तदैव क्षोभयामास त्रैलोक्यं स चराचरं तदक्रुद्धा जगन्मादा चण्डिगापानमुत्तमं पभौ पुनः पुनश्चैव जहासारुणलो जना न विषाणाभ्यां च चण्डिकां प्रतिभूधरान् सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तं मदोद्धूत मुघरागाकुलाक्षरं देवीवाजा गर्जगर्जक्षणं मूढ मधुयावत् पिबाम्यहं मया त्वयि गर्जिष्यन्द्याशुदेवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेन्याक्रम्यकण्डे च शूलेनैनमधायत् तदसोऽपि पदाक्रान्तस्तया निजमुगात्तदः अर्धनिष्क्रान्त देव्या वीर्येण समृद्धः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्त्वा निपादितः തദോഹാ ഹാദം സർം ദൈത്യസൈന്യം നശത പ്രഹർം ച പരം ജഗ്മ സകലാദേപുരാവീ സഹദി മഹർി ഗുർഗന്ധർവദയോദുശ്ചാസരോണാതി ശ്രീമാർക്കേയ പുരാണേ ദീ മഹാത്മ്യേ മഹിഷുരവധോ നമ तृतीयोऽध्यायः